श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामंत्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतिच्छन्दसि घृणीरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपं नामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरः सदा वन्द्यम् ग्रहश्च परिवेष्टितम् ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पादो बृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम् स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरः सदा वन्द्यम् ग्रहश्च परिवेष्टितम् ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पादो बृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च
ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेद रूपम नामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंधो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पादो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेद रूपम नामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंधो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पादो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् वेदरूपः प्रभाकरः
स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविषां पतिः पादो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी
उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पादो बृदस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रियात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंधो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पादो बृदस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रियात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा
जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंधो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविसां पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलं वपुः वेदत्रियात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृह्णीः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंधो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविसां पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलं वपुः वेदत्रियात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं
देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृह्णीः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रियात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपं नामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहश्च परिवेष्टितं ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृह्णीः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रियात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान्
ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेद रूपम नामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरः सदा वन्द्यम् ग्रहश्च परिवेष्टितम् ध्यानन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृह्णी पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविषां पतिः पादो बृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पतेः अयातयामं तं किंचित् देदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् इति श्री आदित्य कवचम श्री सूर्यार्पणमस्तु। ओम श्री सूर्यदेवाय नमः।